आनंद कंदम हत पाप वृंदम वाराणसी नाथम नाथ नाथम श्री विश्वनाथम शरणम प्रपद्ये। विशिष्य मदीयम पत्रम तद्धिता इत्यधिकारे वर्तते। ते तद्धित प्रत्ययाः सन्ति, तेषां विषये वर्तते। तत्रापि प्राग्दिव्यतो अण इति सूत्रम् आधारीकृत्य मम पत्रमस्ति। तत्र तद्धिता इति तत्र पञ्चमहोत्सर्गाः वर्तन्ते इति वयं जानीमः। यथा कंप्यूटर इत्यस्य कृते कथम उपयोगिता अस्ति, तद्धिता इति यदि क्लिक कुर्मः तर्हि पञ्चमहोत्सर्गाः आगमिष्यन्ति। तत्रापि प्राग्दिव्यतो अण इति क्लिक कुर्मः तर्हि तत्र पञ्चचत्वारिंशत् अर्थाः आगमिष्यन्ति। तत्रापि तस्यापत्यमिति क्लिक कुर्मः तर्हि 84 सूत्राणि आगमिष्यन्ति। एवमेव तत्र जातः इति क्लिक कुर्मः तर्हि तत्र किम् आगमिष्यति, 12 सूत्राणि आगमिष्यन्ति। अथ च शेषे इत्यधिकारे 53 सूत्राणि सन्ति। यैः सूत्रैः प्रकृतयः उक्ताः सन्ति, प्रत्ययाश्च उक्ताः वर्तन्ते, तेऽपि आगमिष्यन्ति। 53 प्लस 12 इति 65 सूत्राणि तत्र भव इत्यत्र। एवमेव तत्र जातः इत्यत्रापि अनेन प्रकारेण मदीयं तावत् चिन्तनमस्ति। यत् कंप्यूटर कृते भगवतः पाणिनेया अष्टाध्यायी वर्तते, तस्य कृते संगणक यन्त्रस्य कृते उपयोगिता वर्तते अष्टाध्याय्याः इति तावत् मदीयं कथ्यमस्ति। तत्रापि किञ्चिदेव समयं स्वीकृत्य वक्तुमिच्छामि। तत्र तद्धिता इत्यत्र यदा तद्धिता इति आगमिष्यति तर्हि विचारः तत्र लिखितमस्ति कि तद्धिता इत्यत्र बहुवचनं किमर्थं, यतोहि प्रत्ययः इत्यत्र ये यानि अधिकारसूत्राणि सन्ति तत्र प्रत्ययः परश्च धातोः इति एक वचने अधिकारसूत्राणि सन्ति। तद्धिता इति बहुवचने कथं, तद्धिता इति इत्यत्र बहुवचनं किमर्थं, तदानीम् उच्यते बहुवचनम् अनुक्त समुच्चयार्थं। तेन किं भवति, तेन केचन अनुक्ताः तद्धिताः सन्ति। यथा इदानीमेव आचार्यप्रवरैः हरदत्त शर्मा वर्यैः गामटिका इति शब्दः उपस्थापितः। तत्र गाम शब्दात् टिकच प्रत्ययः, अयं टिकच प्रत्ययः तावत् अनुक्त तद्धित प्रत्ययः, अस्यापि समावेशो भवति बहुवचनेन। अथ च गामाद्यखयो इत्यादीनि यानि वार्तिकानि सन्ति तेषां समेषामपि संग्रहः भवितुमर्हति इति अस्माकं परम्परायाम् एतत् तावत् उक्तं विद्यते। अत्रापि तावत् अनेके विचाराः तद्धिता इत्यत्र कृताः सन्ति, तत् खलु त्यज्यते। इदानीं प्राग्दिव्यतो अण इति सूत्रे त्रयः बिन्दवः वर्तन्ते। शोधपत्रे अपि त्रयः बिन्दवः, प्राग्दिव्यतो अण इत्यत्रापि त्रयः बिन्दवः। उदाहरणार्थं यत् स्वीकृतं तत्रापि त्रयः एव अंशाः स्वीकृताः सन्ति। तस्यापत्यं तत्र भवति, तत्र जातः इति। तत्र उदाहरणानि न वक्ष्यामः। प्राग्दिव्यतो अण इति अंशस्तावत् महत्वपूर्णः प्रतिभाति, यतोहि अत्र तावत् कश्चन नूतनः विचारः कृतः अस्ति। अस्मात् कारणात् तदंशं वक्तुम् इहे समयः अस्ति न। प्राग्दिव्यतो अण इत्यत्र अत्र विचाराः समागताः कि दिव्यत् इति विकृतनिर्देशः किमर्थः। तर्हि एकं सुप्रसिद्धं समाधानमस्ति, एकदेश विकृतमन्यवत् इति परिभाषा भवति। तेन पचतु इत्यादौ पदसंज्ञा सिद्धा भवति। किन्तु द्वितीयं यत् समाधानमस्ति तत् तावत् तद्धितस्य कृते महत्वपूर्णं समाधानमस्ति। तत् सपक्षोऽपि सिद्धान्तीभूतः वर्तते, मन्ये स एव सिद्धान्तीभूतः। कथमिति चेत् यतोहि एकदेश विकृतमन्यवत् इति या परिभाषा वर्तते तस्याः परिभाषायाः ज्ञापनम् अन्येन प्रकारेण भवितुमर्हति। तथा स्थानिवदादेशो नल विधौ इति सूत्रे आदेशग्रहणं किमर्थं, आदेशग्रहणस्य प्रयोजनमेव वर्तते यत् आनुमानिकः आदेशः वर्तते तत्रापि स्थानिवद्भावो यथा स्यात् तस्यापि प्रयोजनं पचति इत्यत्र पदसंज्ञा सिद्धिः वर्तते। द्वितीयं समाधानं किं दत्तमस्ति विकृतनिर्देशस्य, तदानीम् उच्यते विकृतनिर्देशः नास्ति, दिव्यतिथि सता निर्देशः अस्ति। दिवधातोः सत्रि प्रत्ययः, यतोहि तत्रापि अस्माभिः अवधानं देयं कि भगवतः
पाणिनेः इयं पद्धतिः अस्ति। प्राग्दिव्यतो अणित् सूत्रस्य अधिकारः कुत्र पर्यन्तं? प्राग्दिव्यतो अणित् सूत्रस्य अधिकारः चतुर्थाध्यायस्य प्रथमपादस्य 83 सूत्र 83 संख्यात्मकमिदं सूत्रमस्ति प्राग्दिव्यतो अण। इतः आरभ्य चतुर्थाध्यायस्य तृतीयपादस्य अन्तिमं यावत् अस्य अधिकारः वर्तते। तत्र चतुर्थाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं किमस्ति? चतुर्थाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रमस्ति प्राग्वहते ठक्। द्वितीयं सूत्रं किमस्ति? तेन दिव्यति खनति जेत जितम्। तर्हि भगवान् पाणिनिः ठक् प्रत्ययं परित्यज्य दिव्यति पर्यन्तं कथं गच्छति? प्राक् ठको अण इति उच्यते। यतो हि चतुर्थाध्यायस्य तृतीयपादस्य अन्तिमं यावत् अधिकारः प्राक् ठको अण इति उच्यमाने लाघवं वर्तते। लाघवं परित्यज्य प्राक् दिव्यतो अण इति तत्र कथं गच्छति भगवान् पाणिनिः? तदानीं दिव्यति इति अर्थनिर्देशः कृतः अस्ति। अर्थात् प्राक् शब्दः दिक् शब्दः, दिक् शब्द योगे पंचमी विभक्ति भवति अन्यारादि इति सूत्रेण। पंचमी विभक्ति यदा भवति तदानीं दिव्यति तेन दिव्यति इत्यत्र लट् लकारस्य निर्देशः अस्ति। लट् लकारस्य ग्रहणं कर्तुं न शक्यते। कथं? यतो हि अप्रथमासामानाधिकरणम् अस्ति। अतः अप्रथमासामानाधिकरणात् सत्रादेशः कृतः विद्यते लटः स्थाने। अतः प्राक् दिव्यता इति विकृत निर्देशः नास्ति, अपितु प्राक् दिव्यता इति अर्थ निर्देशः कृतः विद्यते। अग्रे यदा वयं गच्छामः तदानीं पुनः भाष्यकारः अपरं विचारं करोति। समयः यदि जायते निमिषद्वयं। प्राक् दिव्यतो अण इति सूत्रे द्वितीयः यः विचारः समागतः स विचारोऽपि अत्यन्तं महत्वपूर्णः अस्ति। कथमिति चेत् वयं सर्वे जानीमः या पृच्छामः कि उपगोः अपत्यं पुमान् औपगवः अणप्रत्ययः केन सूत्रेण? सर्वे वदन्ति तस्यापत्यम् इति सूत्रेण। सुग्ने भवः श्रवणः अणप्रत्ययः केन सूत्रेण? तत्र जातः तत्र सुग्ने जातः तत्र जातः सुग्ने भवः तत्र भवः। किन्तु तत्र महाभाष्यकारेण कैयटेन वा टीकाकारेण वा किं तावत् उक्तं कि प्राक् दिव्यतो अण एते पंचापि महत्सर्गाः विधिसूत्रं वर्तते। कथं विधिसूत्रत्वम् अस्ति? अस्मात् कारणात् अस्य विधिसूत्रत्वं वर्तते। यतो हि विधिसूत्रत्वं कस्मात्? तस्मात् कारणात् विधिसूत्रत्वम् अस्ति। यतो हि यत्र कुत्रापि तावत् अधिकारः क्रियते सा प्रत्ययः अथवा परश्च अथवा धातोः तत्र तावत् अवधेः निर्देशः नास्ति। अवधेः निर्देशः नास्ति। किं कृतमस्ति? अवधेः निर्देशः कृतः प्राक् ग्रहण सामर्थ्यात्। प्राक् दिव्यता इति अवधेः निर्देशः क्रियते। अस्मात् कारणात् अस्य अर्थः प्राक् दिव्यतः यावन्तः अर्थाः सन्ति तान् कैयट लिखति। कैयटस्य इयं पंक्ति प्राक् दिव्यतः यावन्तः अर्थाः तान् सर्वान् अर्थान् अपेक्षा अनेन अण प्रत्ययः भवत् नाम तत्रापि एवमस्ति। यतो हि पंचसु महोत्सर्गेषु समीचीनः प्रश्नः। पंच यद्यपि विचारः न कृतः तथापि नवीनः विचारः समागतः। पंचसु महोत्सर्गेषु इदं प्रथमं महोत्सर्गसूत्रमस्ति। द्वितीयं महोत्सर्गसूत्रमस्ति प्राग् वहते ठक्। तत् वहति इति भवद्भिः उच्यते कि वहति इति कथं स्वीकृतं? यतो हि भगवतः पाणिनेः सूत्रमस्ति लटः सति सानचौ अप्रथमासमानाधिकरणे किं भवति? पंचमी विभक्ति भवति। अप्रथमासमानाधिकरणे सत्रादेशः विधीयते। सत्रादेशः अत्र विहितः अस्ति किन्तु पक्षान्तरो भी वर्तते। वर्तमाने लट् सूत्रादेव लट् इति अनुवर्तते। पुनः लट् ग्रहणम् अत्र किमर्थं कृतमस्ति? तदानीम् अतएव पश्चादुक्तं दिव्यता इत्यत्र नोक्तं। पश्चादुक्तं प्राग् वहते ठक् इति उपसंहारः क्रियते। प्राग् दिव्यतो अण इत्यत्र लटः वर्तमाने लट् सूत्रात् भवतां यः प्रश्नः अस्ति तद्विषये वर्तमाने लट् सूत्रात् लट् इत्यनुवर्तमाने तर्हि क्वचित् क्वचित् किं भवति? प्रथमासामान्याधिकरणे
भवति। अत्र प्रथमासामानाधिकरणं नास्ति। मन्ये लट् ग्रहणं तस्य विचारः खलु न कृतः अस्ति। पश्चात् वक्ष्यामः, पश्चात् विचारे वक्ष्यामः, तद्विषये तु विचारः न कृतः। किन्तु अत्र तावत् महाभाष्यकारः वदति कि अत्र तावत् अस्य विधिसूत्रत्वं दिव्यतिथि सता भाव्यं, सत्रादेशः क्रियते। कथं अतएव प्राक्ठको अणैति सूत्रं विहितम् इति महाभाष्यकारः अस्माकं प्रामाणिकः आचार्यः स वदति। तर्हि अनेन प्रकारेण वक्तुं शक्यते यत् यावन्तः महोत्सर्गाः वर्तन्ते ते सर्वेपि महोत्सर्गाः अत्रापि सप्तविभागः अपि कर्तुं शक्यते। संक्षेपेण सप्तविभागः कर्तुं शक्यते। तथा पञ्चमहोत्सर्गाः सन्ति। अच्च अवशिष्टः ज अर्थः वर्तते। अवशिष्टम् अर्थमादाय अच्च स्वार्थिक प्रत्ययानादाय अवशिष्टार्था के पंचमहोत्सर्गातिरिक्ताः अवशिष्टार्था तदस्यास्तस्मिन् मतुवित्या ते अर्थाः अवशिष्टार्थाः सन्ति। अतः ते अर्थाः च स्वार्थिका प्रत्ययाः सन्ति। सप्तविभागाः कर्तुं शक्यते। तर्हि तदिता क्लिक् कुर्मः तर्हि एते सर्वे आगमिष्यन्ति इति एव उक्त्वा विरमामि। सर्वान् प्रणम्य विरमामि।